ओम मुनित्रयं नमस्कृत्य स्तुतिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितेषु प्रागिवीयप्रकरणे भवामः। प्रकरणस्यास्य प्रथमः पाठः अस्माकं क्रमे गतपाठः सम्पन्नः। तस्मिन् पाठे सर्वादौ दिक्छब्देभ्यः सप्तमी पञ्चमी प्रथमाभ्यो दिग्देशकालेष्वस्तातिः इति सूत्रं पठितं। सप्तम्याद्यन्तेभ्यः दिशि रूढेभ्यः दिग्देशकालवृत्तिभ्यः स्वार्थे अस्ताति प्रत्ययः स्यात् इति तस्य अर्थः अस्माभिः दृष्टः। ततः पूर्वाधावराणामसि पुरधवश्चैषाम् इति सूत्रम् अग्रिमम् अस्माभिः दृष्टं। तत्र पूर्वाधरावराणां नाम एभ्यः नाम पूर्व अधर अवर इति एतेभ्यः शब्देभ्यः अस्तात्यर्थे असि प्रत्ययः भवति। तद्योगे च येषां क्रमात् पुर अध अव एते च आदेशाः भवन्ति इति सूत्रं पठितं। ततश्च अस्ताति च इति सूत्रान्तरं पठितम्। अस्तातौ परे पूर्वादीनां पुरादयः स्युः पूर्वस्यां पुरादयः स्युः इति तस्य अर्थः दृष्टः। किञ्च पूर्वस्यां पूर्वस्याः पूर्वावादिक इत्येतेषु अर्थेषु क्रमशः पुरः पुरस्तात् अधः अधस्तात् अवः अवस्तात् अवरस्तात् इत्यादीनि रूपाणि साधितानि। तत्र अवरशब्दस्य स्थाने अव इति आदेशः विकल्पेन भवति, औ इति आदेशः विकल्पेन भवति इति एतदर्थं तत्र विभाषावरस्य इति सूत्रम् अग्रे पठितम्। तत्र अवरस्य अस्तातौ परे अव स्यात् वा नाम अव विकल्पेन स्यात् इति तस्य अर्थः दृष्टः। अत एव अवस्तात् अवरस्तात् इति रूपद्वयम् अस्माभिः तत्र दृष्टम्। तदनन्तरं तत्र देशार्थे काले अपि इमानि एव रूपाणि एवमेव भवन्ति इति तत्र उक्तम्। प्रत्युदाहरणानि दृष्टानि। दिशि रूढेभ्यः इति किं नाम दिशि दिगर्थे रूढः स्यात् सः शब्दः एवं खलु। अत एव ऐन्द्रियां वसति इत्यत्र न भवति। अस्य स्थाने तत्र अवरादयः एते पुरादयः आदेशाः न भवन्ति। तत्र च सप्तम्याद्यन्तेभ्यः इति किम् इति चेत् पूर्वं ग्रामः गतः इत्यत्र सप्तमी पञ्चमी अथवा प्रथमा नास्ति। अतः कारणादेव तत्र पूर्वशब्दस्य स्थाने पुर् इति आदेशः न भवति। तदनन्तरं दिगादिवृत्तिभ्यः इति किं पूर्वस्मिन् गुरौ वसति इति च उदाहरणं तत्र पठितं। वार्तिकम् एकं नैव तत्र प्रत्युदाहरणानन्तरं तत्र एषापि स्पष्टता कृता यत् असि प्रत्ययः अस्ताति प्रत्ययं प्रबाध्य न प्रवर्तते। तत्र अस्ताति च इति आरम्भः एव ज्ञापकः भवति अथवा इति सूत्रमेव तत्र एतस्य सूत्रस्य विधानमेव तत्र ज्ञापकं भवति इति पठितं। ततश्च दक्षिणोत्तराभ्यामतसुच इति सूत्रं पठितं। दक्षिण अपि च उत्तर इति आभ्याम् अतसुच प्रत्ययः भवति। अस्तातेः च अयम् अपवादः भवति इति अस्माभिः पठितं। दक्षिणतः उत्तरतः इति तत्र रूपद्वयम् अपि साधितं। ततः
विभाषावरावराभ्याम् इति सूत्रम् अस्माभिः अधुना पठनीयं वर्तते। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थम् आसन्। तत्र उक्तं यत् दिग्वर्तित्वे तु सर्वनाम्नः वृत्तिमात्रे इति पुंवत्वेन एव दक्षिणतः इत्यादि सिद्धमिति वाच्यम् स्पष्टार्थत्वात्। अतएव भाष्ये अकारः प्रत्याख्यातः। केचित्तु अकारोच्चारणम् अन्यतः विधानार्थं तेन पुरतः इति सिद्धम् इत्याहुः। परन्तु तत्र उक्तं पुनः समानकालीनम् इत्यादिवत् पुरतः इति प्रामादिकमेव इति बहवः पुरतः इत्यादयः प्रयोगाः न भवन्ति, तत् प्रामादिकमेव इति बहवः विद्वांसः तथा अभिप्रयन्ति इति एतावान् भागः गतपाठे पठितः। अयञ्च प्रथमः पाठः प्रागिवीयप्रकरणस्य अस्माकं क्रमे सम्पन्नः। अधुना तावत् द्वितीयः पाठः प्रागिवीयप्रकरणस्य अस्य अस्माकं क्रमे अर्थः भवति। तत्र अग्रे सूत्रं विभाषावरावराभ्याम् इति भवति। सूत्रस्य पदच्छेदं यदि पश्यामः तर्हि सूत्रे प्रथमं पदं भवति विभाषा इति, द्वितीयं पदं भवति वरावराभ्याम्, पञ्चम्यन्तमिदं पदं भवति परश्च अवरश्च परावरौ। एवं रीत्या इतरेतरयोगद्वन्द्वः भवति। इतरेतरयोगद्वन्द्वस्थात् पञ्चमी विभक्तिः अत्र वर्तते परावराभ्याम् इति। ततः दक्षिणोत्तराभ्याम् अतसुच अस्मात् सूत्रात् अतसुच इति अनुवर्तते। दिक्शब्देभ्यः सप्तमी पञ्चमी प्रथमाभ्यो दिग्देशकालेष्वस्तातिः इति सूत्रम् अस्तादिवर्जम् अनुवर्तते। तद्धिताः ज्ञाप्रातिपदिका प्रत्ययः परश्च समर्थानां प्रथमाद् वा इत्यस्माच्च सूत्रात् वा इति पदम् अनुवर्तते। व्याख्याता कथयति अतसुजिति शेषः, नाम सूत्रे अतसुच् इति योजनीयं तावदेव। न अतसुच् इति प्रत्ययः यः वर्तते सः योजनीयः केवलः, तावदेव कार्यं। नाम पर अपि च अवर आभ्यां शब्दाभ्यां विकल्पेन अतसुच् इति प्रत्ययः भवति। पक्षे अस्तातिः, नाम तर्हि पक्षे कः प्रत्ययः भवेत् इत्यपि खलु जिज्ञासा जायते। अतः तत्र उच्यते पक्षे अस्ताति प्रत्ययो भवति इति भावः। समीचीनं। ततः उदाहरणानि प्रदत्तानि वर्तन्ते, पश्यन्तु। अतसुच् प्रत्ययपक्षे परतः, एवं खलु। कस्मिन् अर्थे? परस्मिन्, परस्यां दिशि, परस्याः दिशः, परा च दिक्। देशार्थः कालार्थोपि स्वीकर्तुं शक्यः यथा यथं। समीचीनम्। अतः पर अतसुचः अतस् इति अवशिष्यते। यस्येति चैतन्येन पर इत्यत्र रेफोत्तरवर्तिनः अकारस्य लोपः क्रियते। पर अतस् परतस् सस्य रुक्तविसर्गे सति परतः इति रूपं तत्र सिद्धं भवति। अवरशब्दादपि उक्तम्। अतः अवरशब्दात् अतसुचि अवरतः इति रूपं भवति। पुनः पक्षे अस्तात् इति प्रत्ययो भवति। अतः अस्तात् प्रत्ययपक्षे पर अस्तात्, तदेव रेफोत्तरवर्तिनः अकारस्य यस्य चैतन्येन लोपः भवति परस्तात् इति रूपं सिद्धं भवति। अवर अस्तात्, अत्रापि अलोपः यस्य चैतन्येन पूर्ववदेव। अतः अवर अस्तात्, अवरस्तात् इति च रूपं तत्र सिद्धं भवति।
समीचीनं। ततः आम् एतावन्त्येव रूपाणि अत्र भवन्ति। एतावानेव च विशेषः अस्मिन् सूत्रे भवति। अग्रिमं सूत्रम् अधुना अस्माभिः पठ्यते। तच्च वर्तते एवम् अञ्चेर्लुक् इति। तत्र सूत्रस्य अर्थः द्रष्टव्यः। अञ्चेः इति षष्ठ्यन्तं पदं भवति। षष्ठीविभक्तेः एकवचनान्तं पदं भवति। लुक् लुक् इति प्रथमान्तं भवति। प्रथमाविभक्तेः एकवचनान्तं भवति। समीचीनं। दिक्शब्देभ्यः सप्तमी पञ्चमी प्रथमाभ्यो दिग्देशकालेष्वस्तातिः इति सूत्रम् अस्तादिवर्जम् अनुवर्तते। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इत्येते च अधिकाराः अत्र लभ्यन्ते। समीचीनम्। ततः सूत्रार्थः अस्ति अस्माभिः ज्ञेयः। मूले पश्यन्तु। अञ्चत्यन्तात् दिक्शब्दात् अस्तातेः लुक् स्यात्। तादृशः दिक्शब्दः अपेक्षितः यः दिक्शब्दः अञ्चन्त्यः भवेत्। नाम अञ्च् इति धातुः यस्य अन्ते भवेत्। एवं किल। अस्तातेः लुक् एव भवति। समीचीनम्। अग्रे कथयति मूले लुक् तद्धितलुकी। एवं किल। तत्र एतेन स्त्रीप्रत्ययस्य लुक् क्रियते खलु। नाम तद्धितलुकि सति स्त्रीप्रत्ययस्यापि लुक् भवति इति भावः। समीचीनं। तर्हि उदाहरणं किं दत्तं? प्राच्यां प्राच्याः प्राचीवादिक् प्राक् इति भवति। समीचीनं। तत्र तदेव दिक्शब्देभ्यः सप्तमी पञ्चमी प्रथमाभ्यो दिग्देशकालेषु अस्ताति इत्यनेन अस्तादिप्रत्ययः भवति। एवं किल। कस्मात् प्राची इति शब्दात् सप्तम्यन्तात् पञ्चम्यन्तात् प्रथमान्तात् च। समीचीनं। प्राची अस्तात् अञ्चेर्लुक् इत्यनेन लुक् भवति। प्राची तावदेव। तदनन्तरं लुक् तद्धितलुकि इत्यनेन स्त्रीप्रत्ययभूतस्य ईकारस्यापि लोपः भवति। प्राच् इति सिद्धं भवति। विभक्तिकार्यं कृत्वा तत्र कुत्वं विधाय चकारस्य कुत्वं विधाय चोः इत्यनेन प्राक् इति रूपं तत्र सिद्धं भवति। तर्हि प्राच्यां दिशि प्राच्याः दिशः प्राची दिक् इति एतेषु त्रिषु अर्थेषु प्राक् इति शब्दः प्रयुज्यते इति भावः। एवमेव उदीच्यां दिशि उदीच्याः दिशः उदीचीदिक् इति येषु अर्थेषु उदीचीशब्दादपि अस्तातिप्रत्ययः केन दिक्शब्देभ्यः सप्तमी पञ्चमी प्रथमाभ्यो दिग्देशकालेष्वस्तातिः इत्यनेन। अतः तत्र तस्य अञ्चेर्लुक् इत्यनेन लुक् भवति अस्तातेः। पश्चात् लुक् तद्धितलुक् इत्यनेन स्त्रीप्रत्ययस्यापि लुक् भवति। उदीच् इति अवशिष्यते। तत्र भसौन्याभावात् अधुना तत्र उद ईत् इत्यपि न भवति। नाम अत्र दकारोत्तरवर्तीयः अकारः भवति। तस्य स्थाने उद ईत् इत्यनेन सूत्रेण ईत्वं विहितं भवति। सोऽपि तत्र न भवति। यतः भस्य एव भवति तत्।
इदानीं ङीपेव अपगतः चेत् तर्हि भत्वाभावात् उद ईत् इत्यस्य सूत्रस्यापि प्रवृत्तिः न भवति। अतः उदक् इत्येव प्रयोगः तत्र श्रूयते इति भावः। समीचीनं। व्याख्याता कथयति प्राच्यामिति लिङ्गविशिष्टपरिभाषया अस्तातेर्लुक् इति। एवं खलु। यतोहि तत्र अञ्चेर्लुक् इत्युच्यते खलु अत्र। तर्हि अञ्च नाम अञ्चशब्दः स्त्रीलिङ्गस्थः एव भवति, नाम स्त्रीलिङ्गान्तः एव भवति इति नास्ति। यद्यपि अञ्चु इति धातुः वर्तते, परन्तु किबादि विधाय तत्र तस्य प्रातिपदिकत्वेन विपरिणामः भवति। तर्हि प्रातिपदिकग्रहणे लिङ्गविशिष्टस्यापि ग्रहणम् इति कृत्वा स्त्रीलिङ्गे विद्यमानः प्राची अपि अत्र ग्राह्यः। अतः तस्मादपि अत्र अस्तातेः लुग् भवत्येव इति तत्र लिङ्गविशिष्टपरिभाषा कारणं भवति इति कथयति व्याख्याता। समीचीनम् इति एतावान् नैव अग्रेपि अस्ति। अग्रे मूले किमुक्तम् एवं देशे काले च एवं किल, नाम देशविशेषः यदि गम्यमानः वर्तते तत्रापि रूपाणि एवमेव भविष्यन्ति। विग्रहे दिशः स्थाने देशशब्दः कश्चन, देशविशेषवाचकः शब्दः कश्चन स्थापनीयः, तावदेव। कालसन्दर्भे कालविशेषवाचकः शब्दः स्थापनीयः। रूपाणि तु एवमेव सर्वत्र भविष्यन्ति सर्वेष्वपि अर्थेषु इति भावः। समीचीनम्। एतावान् विशेषः अस्मिन् सूत्रे भवति। इदानीं वयम् अग्रिमं सूत्रं पश्यामः। अग्रे सूत्रं वर्तते उपर्युपरिष्टात् इति। तत्र कथयति, नाम आदौ अस्य अस्माभिः पदच्छेदः द्रष्टव्यः। सूत्रे प्रथमं पदं वर्तते उपरि, तद् अव्ययम् अस्ति। उपरिष्टात् इति अपि अव्ययमेव वर्तते। ततः दिक्छब्देभ्यः सप्तमी पञ्चमी प्रथमाभ्यो दिग्देशकालेषु अस्तातिः इति सूत्रं अस्तातिवर्जमनुवर्तते। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इत्येते च अधिकाराः अत्र लभ्यन्ते। समर्थानां प्रथमाद्वा एतस्मात् वा इत्यपि अस्मिन् प्रकरणे अधिकारः प्रचलन् अस्त्येव। समीचीनम्। तत्र मूले सूत्रार्थः कृतः कः अवलोक्यताम्। अस्तातेः विषये ऊर्ध्वशब्दस्य उपादेशः स्यात् इति। अस्तादिप्रत्ययस्य विषयः यदि गम्यमानः अस्ति तर्हि ऊर्ध्वशब्दः यः वर्तते तस्य स्थाने उप इति आदेशो भवति। समीचीनम्। ततः कथयति रिल् रिष्टातिलौ च प्रत्ययौ। ततः रिल् इति प्रत्ययः अपि भवति, रिष्टातिल् इत्यपि प्रत्ययः भवति। वयं जानीमः रिलि सति उपरि इति रूपं सेत्स्यति, लकारस्य इति संज्ञा वर्तते। अष्टातिल् इति सति उपरिष्टात् इति च सेत्स्यति। अष्टातिल् इति न, रिष्टातिल् इति प्रत्ययः सति च उपरिष्टात् इति च सेत्स्यति। एवं खलु। ततः उदाह्रियते उपरि उपरिष्टाद् वा वसति। कथयति ऊर्ध्वस्य उपभावः रिल् प्रत्ययः रिष्टातिल् प्रत्ययश्च इति भाष्यं। नाम भाष्ये अस्य सूत्रस्य व्याख्यानसन्दर्भे एवम् उक्तं वर्तते इति। तस्यैव अर्थः, नाम स एव अर्थः मूले अपि उक्तः वर्तते। तदाह अस्तातेर्विषये इति। नाम भाष्यस्य वाक्यं मनसि कृत्य एव अयं सूत्रार्थः अत्र उक्तः वर्तते ग्रन्थकारेण।
अतः उपरि उपरिष्टात् वा वसति, उपरि उपरिष्टात् वा आगतः, उपरि उपरिष्टात् वा रमणीयम्। एवं खलु। एवं रीत्या त्रीणि उदाहरणानि अत्र सम्भवन्ति। तदेव कथयति व्याख्याता। वसति, आगतः, रमणीयम् इति विभक्तित्रयस्य यथासङ्ख्यम् उदाहरणं। विभक्तित्रयस्यापि इदम् उदाहरणं भवति इति भावः। एवं खलु। उपरि उपरिष्टात् वा वसति, उपरि उपरिष्टात् वा आगतः, उपरि उपरिष्टात् वा रमणीयं। तर्हि सर्वत्रापि नाम दिग्देशकालभेदात् अर्थभेदः स्यात्, परन्तु प्रक्रिया तु समाना अस्ति। एवं खलु। ऊर्ध्वशब्दात् एव सप्तम्यन्तात् पञ्चम्यन्तात् प्रथमान्तात् वा रिल् प्रत्ययः रिष्टात् इल् च प्रत्ययः भवति। ऊर्ध्व इत्यस्य स्थाने च उप इति आदेशः एतेन सूत्रेण निपात्यते। अतः उप रिल्, रिलः रि अवशिष्यते, उपरि। इदम् अव्ययं भवति, उपरि इत्यवशिष्यते। नाम सुप्रत्ययः आयाति, तस्य अव्ययादाप्सुपः इत्यनेन लोपः भवति इति भावः। तदनन्तरं रिष्टातिल्, ऊर्ध्वशब्दस्य शब्दात् रिष्टातिल् प्रत्ययः, अयमपि लित् वर्तते। अत्रापि रिष्टातिल् इत्यस्य प्रत्ययस्य रिष्टात् इत्येव अवशिष्यते। इकारः उच्चारणार्थकः तत्र ज्ञेयः। अतः उपरिष्टात् मेलनेन उपरिष्टात् इति रूपं तत्र सिद्धं भवति। एवं खलु। ततः एतत् सूत्रस्य इमानि उदाहरणानि सिद्धानि भवन्ति। एतत् सूत्रगतः विशेषः अपि सम्पन्नः भवति। अग्रे सूत्रं वर्तते। किं सूत्रं वर्तते? पश्चात्। गतसूत्रेण तु तत्र ऊर्ध्वशब्दस्य विषये उक्तं, नाम ऊर्ध्वशब्दात् एतौ प्रत्ययौ अपादेशश्च भवति। अत्र पश्चात् इत्यस्मिन् सूत्रे एकमेव पदं भवति, अव्ययपदं च इदं भवति। अस्य सूत्रस्य कः अर्थः इति चेत् मूले पश्यामः। अपरस्य पश्च भावः आतिश्च प्रत्ययः अस्तातेर्विषये इति। नाम अत्र कस्य शब्दस्य स्थाने किं निपात्यते इति भाष्ये उक्तं वर्तते। भाष्ये किम् उक्तं वर्तते तद् व्याख्याता कथयन्नस्ति। पश्यन्तु। अपरस्य पश्च भावः, अपर इत्यस्य स्थाने पश्च इति आदेशः भवति इति भावः। आतिश्च प्रत्ययः, आति इति प्रत्ययः भवति, तस्य इकारः तत्र न स्वीक्रियते, सः उच्चारणार्थकः भवति, आत् इति अवशिष्यते। अतः पश्च आत्। तदनन्तरं पश्च इत्यत्र विद्यमानस्य अकारस्य लोपः भवति। पश्चात्, पश्च आत् मेलनेन पश्चात् इति रूपं तत्र सिद्धं भवति। कथयति प्रत्यये इकारः उच्चारणार्थः, सः विषयः पूर्वमेव उक्तश्च अस्माभिः। अस्मिन् प्रत्ययः इकारः वर्तते, सः तावत् उच्चारणार्थकः एव वर्तते, तस्य इतसंज्ञा इत्यादिकं किमपि नास्ति। समीचीनम्। अग्रे तदेव च मूलेपि उक्तम्। अपरस्य पश्चभावः आतिश्च प्रत्ययः अस्तातेर्विषये। अस्ताते नाम अस्तातिः यस्मिन् अर्थे भवति तस्मिन्नेव अर्थे अत्रापि भवति। अतः एव दिक्शब्देभ्यः सप्तमी पञ्चमी प्रथमाभ्यो दिग्देशकालेषु अस्ताति इति सूत्रम् अस्तातिवर्जमत्र अनुवर्तते। अन्येपि तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एते च अधिकाराः अपि अत्र लभ्यन्ते। समीचीनम्। अग्रे अधुना सूत्रं पठनीयं वर्तते। अग्रिमं सूत्रं वर्तते उत्तराधरदक्षिणादातिः इति। तत्र उत्तराधरदक्षिणात्
इति एकं पदं भवति। पञ्चम्यन्तं पदं भवति, पञ्चमी विभक्तेः एकवचनान्तं भवति। आतिः, आतिः इति प्रथमान्तं भवति, प्रथमाविभक्तेः एकवचनान्तं भवति। समीचीनम्। कः सूत्रस्य अर्थः इति चेत् तद् द्रष्टव्यं वर्तते, परन्तु ततः पूर्वमत्र किं किम् अनुवर्तते इत्यपि द्रष्टव्यम्। दिक्शब्देभ्यः सप्तमी पञ्चमी प्रथमाभ्यो दिग्देशकालेषु अस्तातिः इति सूत्रम् अस्तादिवर्जमनुवर्तते। ततः तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इत्येते अन्ये च अधिकाराः अपि अत्र अनुवर्तन्ते। ततः तत्र सूत्रस्य अर्थः द्रष्टव्यः वर्तते। मूले तु साक्षात् उदाहरणानि एव दत्तानि। अर्थः स्पष्टः अस्ति। व्याख्याता कथयति आति प्रत्यये इकारः उच्चारणार्थः, अस्तातेरपवादः, नाम अस्तादिप्रत्ययस्य अयम् अपवादो भवति इति भावः। तर्हि उत्तर अधर दक्षिण एतेभ्यः शब्देभ्यः आति इति प्रत्ययः भवति इति भावः, तस्य आत इति अवशिष्यते। एवं खलु? तदेव अर्थः स एव। सप्तमी तत्र दिक्शब्देभ्यः सप्तमी पञ्चमी प्रथमाभ्यो दिग्देशकालेषु अस्तातिः, अर्थः स एव अत्रापि ग्राह्यः। समीचीनम्। अस्तु, तर्हि उदाहरणं। मूले उदाहरणं दत्तं प्रथमतया तत्र उत्तरात्, तदनन्तरम् अधरात्, तदनन्तरं दक्षिणात् इति। तत्र तदेव उत्तरस्याम्, उत्तरस्याः, उत्तरा वा दिक् इत्यादयः विग्रहाः तत्र कर्तव्याः। उत्तरा इति शब्दात् आतिप्रत्ययः भवति। उत्तरा आति। तदनन्तरं यस्य चेत्यनेन आलोपः भवति। उत्तर आत्, आति इत्यस्य आत् अवशिष्यते। उत्तरात् सुप्रत्ययः तस्य अव्ययादाप्सुपः इत्यनेन लुक् भवति। उत्तरात् इति रूपं सिद्धं भवति। के अर्थाः अस्य उत्तरात् इत्यस्य? उत्तरस्यां दिशि, उत्तरस्याः अथवा उत्तरा दिक् अथवा देशः अथवा कालः, नाम देशवाचकः कश्चन शब्दः अथवा कालवाचकः कश्चन शब्दः अपि अथवा कश्चन अर्थः अपि तत्र बोधयितुम् अथवा अवगन्तुं शक्यः। समीचीनम्। अन्यानि अपि उदाहरणानि एवमेव सेत्स्यन्ति। अधर इति वर्तते खलु। अधरस्याम्, अधरस्याः, अधरावादिक्, तत्र अधरः शब्दात् आतिप्रत्ययः। आलोपः अधरात्, आति इत्यस्य आत् अवशिष्यते। इदमपि अव्ययभूतमेव भवति। समीचीनम्। एवमेव दक्षिणा इति शब्दादपि दक्षिणस्यां, दक्षिणस्याः, दक्षिणां दिक् इत्यादिषु विग्रहेषु आतिप्रत्यये परतः दक्षिणात् इति रूपं सिद्धं भवति। अतः उत्तरात्, अधरात्, दक्षिणात् इति एतेषु एतावान् विशेषः भवति। अग्रे तत्र सूत्रम् अधुना अस्माभिः पठनीयं वर्तते अग्रिमं। तच्च सूत्रं भवति एवम्। येन वन्यतरस्यामदूरे पञ्चम्याः इति। समीचीनम्। तत्र एनप् इति प्रथमान्तं भवति, प्रथमाविभक्तेः एकवचनान्तं भवति। अन्यतरस्याम् इति विभक्तिप्रतिरूपकम् अव्ययं भवति। अदूरे इति सप्तम्यन्तं भवति, सप्तमी विभक्तेः एकवचनान्तं भवति। अपञ्चम्याः इति च पञ्चम्यन्तं पदं भवति, पञ्चमी विभक्तेः एकवचनान्तं भवति। न पञ्चमी, अपञ्चमी, तस्याः अपञ्चम्याः इत्येवं विग्रहः तत्र ज्ञेयः नैतत्पुरुषत्वेन। समीचीनम्। ततः
अत्र किं किम् अनुवर्तते इति द्रष्टव्यम्। उत्तराधरदक्षिणादातिः इत्यस्मात् उत्तराधरदक्षिणात् इत्यनुवर्तते। ततः दिक्शब्देभ्यः सप्तमी पञ्चमी प्रथमाभ्यो दिग्देशकालेषु अस्तातिः इति सूत्रम् अस्तातिवर्जम् अनुवर्तते। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद्वा इत्यतः च वा इत्येते च अधिकाराः अत्र लभ्यन्ते। समीचीनम्। मूले सूत्रार्थः उक्तः वर्तते। किम्? सूत्रार्थस्य कथनात् पूर्वं व्याख्याता किञ्चित् कथयन्नस्ति। किम्? अपञ्चम्याः इति प्रागसेः इति भाष्यम्। असेः पूर्वम् अपञ्चम्याः इति तत्र पदं यद्वर्तते तस्य अनुवर्तनं भवति इति भावः। असि इति अग्रे कस्मिन् सूत्रे आगतम् इति द्रष्टव्यं वर्तते। एवं किल? व्याख्याता एव तत्र स्पष्टीकरणं कुर्वन् वर्तते। नाम असिः नाम क्व वर्तते इति चेत् तत् कथयति सूत्रक्रमे पूर्वाधर अर्थात् पूर्वाधरावराणामसि पुरधवश्चैषाम् इति 29 सूत्रं वर्तते खलु। तत्र यः असिः विहितः, यः असि प्रत्ययः विहितः, सः असि प्रत्ययः अत्र अवगन्तव्यः इति भावः। इतः आरभ्य तावत् ततः पूर्वम् असि तत्र अपञ्चम्याः इत्यस्य अनुवर्तनं गच्छति इति भावः। नाम अधुना पञ्चमी या पठिता आसीत् तत्र सूत्रदिक्शब्देभ्यः इत्यादिषु, तस्याः अधुना अग्रे सम्बन्धः नास्ति। उत्तरादिभ्यः इति अर्थात् मूले सूत्रार्थं कथयति। पश्यन्तु, उत्तरादिभ्यः येन वा स्यात्। एवं खलु, उत्तरादयः ये शब्दाः वर्तन्ते तेभ्यः एनप् इति प्रत्ययः विकल्पेन भवति। उत्तर अधर दक्षिण एते उत्तरादयः वर्तन्ते खलु, तेभ्यः अग्रे किमुक्तम्? येन वा स्यात् अवधि अवधिमतोः इति अदूरशब्दस्य व्याख्यानमिदं वर्तते। तत् कथयिष्यति अपि। अवधिमतोः सामीप्ये पञ्चमीं विना, नाम सामीप्यार्थे गम्यमाने परन्तु पञ्चमीं विना एव, नाम पञ्चम्याः तत्र उत्तरादिभ्यः विकल्पेन एनप् न वक्तव्यः। तत्र तु पूर्वं यः प्रत्ययः विहितः स एव भविष्यति। अत्र पञ्चमीं विहाय एव एनप् वर्तते इति भावः, इति सूत्रस्य अर्थः। व्याख्याता कथयति अदूरे इत्येतद्व्याचष्टे। नाम अदूरे इत्यस्य पदस्य अर्थं कथयति। किम्? अवध्यवधिमतोः सामीप्ये इति। एवं खलु, अवधिः यः वर्तते, अवधिमान् च यः वर्तते, अवधिः अस्य वर्तते इति कृत्वा अयम् अवधिमान् वर्तते। सम्यक्। अतः किमुक्तम्? अवधिमतोः सामीप्ये, नाम सामीप्ये वक्तव्ये एव इति। एवं खलु, अवधिः नाम कश्चन प्रारम्भविशेषः अथवा सीमाविशेषः। सः यस्य वर्तते सः अवधिमान् भवति इत्युच्यते। एवं खलु। अतः तत्र अयं सूत्रार्थः भवति। उदाहरणानि तु साधनीयानि वर्तन्ते। पञ्चमीं विनेति अग्रे व्याख्याता कथयति पञ्चम्यन्तात् न भवति इत्यर्थः। नाम एषा व्यवस्था पञ्चम्यन्तात् नास्ति, तत्तु उक्तमेव। आम्, तर्हि अग्रे वक्ष्यति, परन्तु ततः पूर्वं मूले अस्ति किञ्चित् उच्यमानम्। उदाहरणानि दीयमानानि सन्ति। उत्तरेण, अधरेण, दक्षिणेन,
पक्षे यथा स्वं प्रत्ययाः इति। एवं खलु। तर्हि उत्तरेण विग्रहः कः? उत्तरस्याम् उत्तरावादिक्। उत्तरस्याः इति न भवितुमर्हति, यतोहि पञ्चम्याः निषेधः खलु कृतः वर्तते। एवम् अधर इत्यत्र अधरेण इत्यत्र अधरस्याम् अधरा इति वा विग्रहः कर्तव्यः। समीचीनं। दक्षिणेन इत्यत्र दक्षिणस्यां दक्षिणा इति उभयथापि विग्रहः कर्तुं शक्यते। पञ्चम्यन्ततया अत्र न दृश्यते विग्रहवाक्यं। समीचीनं। तर्हि अत्र तदेव उत्तरशब्दात् एनप् प्रत्ययः। उत्तर एनप्, एनपः एन अवशिष्यते। उत्तर इत्यत्र रेफोत्तरवर्तीयः अकारः, तस्य अकारस्य लोपः भवति। एवं खलु। अथ उत्तर एन, उत्तरेण अणत्वं भवति, उत्तरेण इति रूपं सिद्धं भवति। इदमपि अव्ययमेव भवति। समीचीनम्। अधरेण इत्यपि एवमेव। अधरा, अधरस्याम् अधरा इति तत्र विग्रहः भवति। पञ्चम्यन्तं विग्रहेण श्रूयते। अतः अधरा आम् एनप्, एनपि सति तदेव। यस्य च इत्यनेन आलोपः भवति। अधर् एन, अधरेण। अत्रापि अधरेण एवमेव, दक्षिणेन इत्यपि एवमेव। दक्षिणा एनप्, दक्षिणा एन, दक्षिण एन, दक्षिणेन इति रूपं च अत्रापि सिद्धं भवति। अग्रे व्याख्याता कथयति यथा स्वम् इति। मूले उक्तं तद् पश्यन्तु। पक्षे यथा स्वं प्रत्ययाः कथयति। एनवबहव पक्षे अस्तातिः असिः आतिश्च इत्यर्थः। इतोपि त्रिविधाः प्रत्ययाः अत्र भवन्ति इति भावः। तर्हि अस्तातिपक्षे तु रूपाणि साधितानि एव अस्माभिः। एवं खलु। तत्र उत्तरस्तात् एवं खलु। अपि च तत्र दक्षिणोत्तराभ्याम् अतसुच इत्यत्र अतसुचः पक्षे अस्तातिः न भवति। उत्तरशब्दात् तु तत्र अतसुच एव भवति। अतः उत्तरतः दक्षिणतः इति रूपद्वयं भविष्यति। समीचीनं। व्याख्यात्रा तु यदुक्तं किं तत्र यथा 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 स्वम् अर्थात् भावे पक्षे च अस्तातिः असिः आति इत्यत्र। न अस्तातिः असिः आतिः एते ये वर्तन्ते, येभ्यः यस्य योग्यता वर्तते तेभ्यः सः तस्मात् सः प्रत्ययः अत्र भविष्यत्येव इति भावः। उत्तर इत्यस्मात् अतसुच एव भविष्यति उत्तरतः, दक्षिण इत्यतः अपि दक्षिणतः इति भविष्यति। समीचीनम्। अधर इत्यस्य तु अस्तातिः अपि भवितुमर्हति। अधस्तात्, अधः असि प्रत्ययपक्षे अधः इत्यपि भवितुम् अर्हति। आतिप्रत्ययः अपि अत्र उच्यमानः वर्तते। आतिः, आतिः चेत् उत्तरादर्दक्षिणादातिः इत्यनेन खलु भविष्यति। आम्, तर्हि उत्तरात् अधरात् इत्यपि, उत्तरात् दक्षिणात् अधरात् इति अपि तत्र रूपं भविष्यति। तर्हि एतावन्ति रूपाणि अत्र विकल्पेन सेत्स्यन्ति। समीचीनम्। अग्रे व्याख्याता कथयति दिक्शब्दमात्रादिति। मूले पश्यन्तु। इह केचित्तु उत्तरादीन् अनुवर्त्य दिक्शब्दमात्रात् एनपम् आहुः। एवं खलु। उत्तरादीन् अनुवर्त्य व्याख्याता कथयन्ति इदं सर्वं नाम कथं सम्भवति इति कथयन् अस्ति। अञ्चन्त्यन्तात् तु नेदम्। तत्र भिन्नः विषयः। अस्तु, किमुक्तं मौल्ये। इह केचित्तु उत्तरादीन् अनुवर्त्य दिक्शब्दमात्रात् एनपम् इच्छन्ति। उत्तर अधर दक्षिण
एते ये शब्दाः वर्तन्ते तेन एव एनपम् आहुः, नाम एनप्रत्ययः तेन एव भवति। एवं खलु, पूर्वेण ग्रामः अपरेण ग्रामः इति कथयन्ति। नाम एनवन्येतरस्यां दूरे इत्यत्र पूर्व अधर अपर, एवं खलु, एतेभ्यः एव तत्र दिक्शब्दमात्रात् एव एन प्रत्ययः भवति इति केचन कथयन्ति। एवं किल। अतः पूर्वेण ग्रामम् अपरेण ग्रामम् इत्यादयः अपि प्रयोगाः सिद्ध्यन्ति इति भावः। वस्तुतः एतत् शब्दत्रयस्य तु अत्र अनुवर्तनं भवत्येव। आम्, अधरशब्दः न अत्र गृहीतः मध्ये। ये एवम् इच्छन्ति, दिक्शब्दमात्रः यः शब्दः तस्मादेव एनप्। अधरशब्दः अत्र तर्हि दिक्शब्दत्वेन न परिगण्यमानः अस्ति इति भाति। यतः तस्य केवलः दिक्शब्दार्थः एव न भवति खलु, तस्य तु अन्येपि अर्थाः बहवः भवन्ति। अतः तस्मान्न इति केचन कथयन्ति इति अभिप्रायः। समीचीनं। तदेव व्याख्याता किं कथयति, अञ्चन्त्यन्तात् तु नेतम्। अञ्चन्त्यन्तात् तु अयं प्रत्ययः न भवति इति एनप्। एनप् इति न भवति। कुतः? व्यवस्थितविभाषाश्रयणात् इति। एनमन्यतरस्याम् अन्यतरस्याम् इति विभाषा खलु तत्र वर्तते। सा च विभाषा व्यवस्थितविभाषा वर्तते। व्यवस्थितविभाषयापि कार्याणि भवन्ति, बहूनि साध्यन्ते अस्माभिः इत्यपि अस्माभिः गतसूत्रे, नाम तत्र प्रथमे भागे अयं विषयः पठितः ज्ञातः च। एवं किल। कथयति, तेन प्राचेन ग्रामम् इत्यादि न भवतीत्याहुः इति। ओह, तर्हि अधरविषये नास्ति, नाम प्राचीविषये वर्तते। प्राचेन ग्रामं, तर्हि प्राची इत्यस्मात् एनपि सति प्राचेन इति न भवति। तर्हि अधरशब्दविषये नास्ति, अत्र प्राच इति शब्दविषये वर्तते। इत्येवं रीत्या प्रयोगाः न सम्भवन्ति इति केचन कथयन्ति इति अभिप्रायः। समीचीनं, सम्यक्। एतावान् विशेषः अस्मिन् सूत्रे भवति। इदानीं वयम् अग्रिमं सूत्रं पठामः। अग्रे सूत्रं वर्तते, दक्षिणादाच् इत्यस्ति। सूत्रे द्वे पदे स्तः। दक्षिणात् इति एकं पदं वर्तते, पञ्चम्यन्तं भवति, पञ्चमी विभक्तेः एकवचनान्तं भवति। आच्, आच् इति प्रथमान्तं भवति, प्रथमाविभक्तेः एकवचनान्तं भवति। समीचीनं। दिक्शब्देभ्यः सप्तमी पञ्चमी प्रथमाभ्यो दिग्देशकालेष्वस्थातिः इति सूत्रम् अस्तातिवर्जमनु वर्तते। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च। एवं किल। तत्र अपञ्चम्याः इत्यस्य चापि पदस्य अनुवर्तनं भवति। कुतः? एनमन्यतरस्यां दूरे पञ्चम्याः इत्यस्मात्। समर्थानां प्रथमाद् वा तस्मात् वा इत्यपि अनुवर्तते। व्याख्याता कथयति, अस्तातेर्विषय इति। मूले पश्यन्तु, मूले पश्यामः। अस्तातेर्विषये दक्षिण इति शब्दात् आच् इति प्रत्ययः भवति इति सूत्रस्य अर्थः। अस्तातेः विषयः कः? तदेव दिक्शब्देभ्यः सप्तमी पञ्चमी प्रथमाभ्यो दिग्देशकालेष्वस्थातिः इति। कथयति, एतेन अदूरे इति नानुवर्तते इति सूचितम्। अस्तातेर्विषये
तस्मात् एनमन्यतरस्यां दूरे इति अदूरार्थः यः वर्तते सः भिन्नार्थः भवति अस्तातेः यः अर्थः तस्मात्। अतः अदूरे इति तु अत्र नानुवर्तते इति कथनाय एव, इति ध्वननाय तत्र अस्तातेर्विषये इति तत्र स्पष्टतार्थं लिखितवान् ग्रन्थकारः। समीचीनम्। उदाह्रियते दक्षिणा वसति। सम्यक्। कथं विग्रहः? दक्षिणस्यां दक्षिणा, यतः अपञ्चम्याः इत्यपि खलु पदम् अनुवर्तते, अतः पञ्चम्यन्तात् तु इदं न भविष्यत्येव। अतः दक्षिणस्यां दक्षिणा इति द्विविधः विग्रहः तत्र भवति। समीचीनं। ततः अग्रे नाम तदेव दक्षिणा इति शब्दात् आच् इति प्रत्ययः भवति। दक्षिणा आ यस्य चैतन्येन आलोपः भवति, दक्षिण आ दक्षिणा इति रूपं तत्र सिद्धं भवति। सम्यक्। ततः अग्रे दक्षिणादागतः प्रत्युदाहरणं किमपि चिन्त्यते खलु? अपञ्चम्याः इति किं नाम पञ्चम्यन्तात् न भवति, तत्र तु वाक्यमेव वक्तव्यं। दक्षिणात् आगतः इति एतावत् वाक्यमेव तत्र अस्माभिः स्पष्टतया वक्तव्यं भवति इति भावः। समीचीनं। व्याख्याता कथयति एतेन अदूरेति नानुवर्तते इति सूचितम्। एवञ्च अग्रे कथयन्नस्ति आच् प्रत्यये उत्तराधरदक्षिणादात् इति आति प्रत्यये उत्तराधरदक्षिणादातिः इति वक्तव्यं खलु? सत्यं सत्यम्। अत्र त इत्येव लिखितवान् एषः, तिः इति कर्तव्यम् अत्र। आतिप्रत्यये दक्षिणोत्तराभ्याम् अतसुचि अतसुचि च त्रीणि रूपाणि भवन्ति, नाम त्रिविधानि रूपाणि अत्र भवन्ति इति भावः। दक्षिणात् इति तु सिद्धमेव खलु? पुनः आच् प्रत्यय परतः दक्षिणा इति द्वितीयं, न दक्षिणा इति प्रथमं, दक्षिणात् इति द्वितीयम्, अतसुचि दक्षिणतः इति तृतीयं च रूपम् अत्र सम्भवति। आहत्य त्रीणि रूपाणि अत्र सम्भवन्ति। अर्थस्तु स एव, कः? अस्तातेः यः अर्थः वर्तते। पञ्चम्यन्तात् प्रत्ययः न भवति इति एतावान् तु विशेषः अत्र वर्तते एव। समीचीनं। ततः अग्रे अत्र सूत्रं भवति एवं। कथं सूत्रं वर्तते? आहि च दूरे इति। सूत्रे आहि इति एकं पदं भवति, प्रथमान्तं भवति, लुप्तप्रथमान्तम् इदं पदं भवति। च इति अव्ययपदं भवति। दूरे इति सप्तम्यन्तं पदं भवति, सप्तमी विभक्तेः एकवचनान्तं पदं भवति। प्रकृते दक्षिणादात् इत्यनुवर्तते। एनमन्यतरस्यां दूरे पञ्चम्याः इत्यस्मात् अपञ्चम्याः इति अनुवर्तते। दिक्शब्देभ्यः सप्तमी पञ्चमी प्रथमाभ्यः दिग्देशकालेष्वस्तातिः इति सूत्रम् अस्तातिवर्जम् अनुवर्तते। ततश्च तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च अव्ययादाप्सुपः क्षन्तव्यः समर्थानां प्रथमाद् वा इत्यतः च वा इत्यस्य अनुवर्तनं भवति। समीचीनं। कथयति अग्रे आहि च दूरे, नाम दक्षिणाशब्दादिति शेषः। नाम दक्षिणाशब्दात् आहि प्रत्ययोऽपि भवति इति भावः। अस्य आहि इति एव अवशिष्यते। अत्र इकारः उच्चारणार्थकः इतसंज्ञकः वा नास्ति। अतः तत्र दक्षिणस्यां दक्षिणा इति अर्थे आहि प्रत्ययपक्षे दक्षिणादाहि इति रूपं सिद्धं भवति। सुबुत्पत्तिः भवति, अव्ययादाप्सुपः इत्यनेन तस्य लोपः भवति, दक्षिणादाहि इत्येव रूपं तत्र लभ्यते। समीचीनं। कथयति चादाजिति। मूले तर्हि
चात् आच् नाम चकारात् अत्र आच् प्रत्ययो भवति, अतः आचः पक्षे दक्षिणा इति अपि रूपं भवति इति भावः कथयति। तथा दूरे उक्तरूपत्रयेण सह चत्वारि रूपाणि इति भावः। एवं खलु दूरार्थे तत्र येन वन्यतरस्याम दूरे पञ्चम्याः दक्षिणा इत्यपि अस्ति खलु, तर्हि दक्षिणेन इत्यपि रूपं तत्र अवगन्तव्यम्। आहत्य चत्वारि रूपाणि भवन्ति इत्युक्तम्। दक्षिणा हि दक्षिणा दक्षिणात् दक्षिणतः इमानि रूपाणि अत्र भिन्नभिन्नप्रत्ययपक्षे अवगन्तव्यानि। समीचीनम् इति एतावान् विशेषः एतत् सूत्रगतः भवति। अधुना अग्रे तत्र सूत्रं वर्तते उत्तराच्च इति। सूत्रे द्वे पदे स्तः, उत्तरात् इति एकं, च इति च अपरम्। सम्यक्। उत्तरात् इति पञ्चम्यन्तं पदं भवति, पञ्चमी विभक्तेः एकवचनान्तं भवति। च इति तु अव्ययपदं भवति। कथयति आच आहि च इति शेषः। नाम तत्सर्वमत्र अपि अनुवर्तते यद्गतसूत्रे अनुवृत्तं। किम् अत्र अन्यः नाम आहि च दूरे इत्यस्मात् आहि इत्यस्यापि अनुवर्तनम् अत्र भविष्यति। येन वन्यतरस्याम दूरे पञ्चम्याः इत्यस्मात् अपञ्चम्याः इत्यस्य अनुवर्तनं। दिक्शब्देभ्यः सप्तमी पञ्चमी प्रथमाभ्यो दिग्देशकालेष्वस्तातिः इति च सूत्रम् अस्तातिवर्जम् अनुवर्तते। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च। किञ्च येन वन्यतरस्याम दूरे अपञ्चम्याः इत्यस्मात् सूत्रात् अपञ्चम्याः इत्यपि अनुवर्तते। सम्यक्। अतः सूत्रस्य कः अर्थः इति चेत् सप्तम्यन्तात् प्रथमान्ताच्च उत्तर इति शब्दात् आहि प्रत्ययः भवति दूरार्थे गम्यमाने अस्तातेः विषये। एवं खलु अस्तातेः विषयः दिग्देशकालेष्वस्तातिः इति भवति। सम्यक्। व्याख्याता कथयति आच् आहि चेति शेषः नाम उत्तराच्च नाम उत्तर इति शब्दात् आच् इति प्रत्ययोऽपि भवति, आहि इत्यपि भवति इति भावः। अग्रे कथयति अतसु च आतिना च चत्वारि रूपाणि नाम आहत्य चत्वारि रूपाणि अत्रापि भवन्ति। आहि प्रत्ययपक्षे उत्तराहि, आति प्रत्ययपक्षे तत्र नैव आच् प्रत्ययपक्षे उत्तरा। एवं खलु आच् अपि च आहि, आच् पक्षे प्रत्ययपक्षे उत्तरा, आहि प्रत्ययपक्षे आहि उत्तराहि। अतसु च प्रत्ययपक्षे उत्तरतः, आति प्रत्ययपक्षे उत्तरात्। एवं रीत्या चत्वारि रूपाणि अत्र सम्भवन्ति इति अस्माकं निरभ्रमतायै साक्षात् स्पष्टतया एव व्याख्यात्रा उक्तम्। समीचीनम्। एतावान् विशेषः अस्मिन् सूत्रे भवति। अधुना वयं तत्र अग्रिमं सूत्रं पठामः। अग्रे उच्यते, अग्रे सूत्रं वर्तते संख्याया विधार्थेधा इति। सूत्रे प्रथमं पदं वर्तते संख्यायाः। पञ्चम्यन्तम् इदं पदं भवति, पञ्चमी विभक्तेः एकवचनान्तं भवति। विधार्थे इति सप्तम्यन्तं भवति, सप्तमी विभक्तेः एकवचनान्तं भवति। वा इति लुप्त प्रथमाकं क्षन्तव्यः, वा इति न धा इति वर्तते अग्रिमं पदम्। इदं लुप्तप्रथमाकं वर्तते, प्रथमान्तम् एव वर्तते, परन्तु प्रथमायाः लोपः तत्र सौत्रत्वात् अवगन्तव्यः। समीचीनं। ततः तत्र
सूत्रस्य अर्थः द्रष्टव्यः वर्तते। ततः पूर्वमत्र किं किम् अनुवर्तते इति द्रष्टव्यं। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एते अधिकाराः अत्र लभ्यन्ते। समर्थानां प्रथमाद् वा एतस्मात् वा इत्यपि अनुवर्तते। तदिदं सर्वम् अस्माभिः स्मर्तव्यं भवति। समीचीनं। कथयति विधा शब्दस्य अर्थः प्रकारः। व्याख्याता कथयति एवं खलु। विधा शब्दस्य अर्थः प्रकारः विधार्थः। नाम विधार्थः प्रकारः। प्रकारः अत्र विधा शब्देन उच्यते इति भावः। कुतः कथयति अग्रे। विधा विधौ प्रकारे च इत्यमरः। अमरकोशे अपि अर्थः अत्र साक्षात् दृश्यते इति भावः। कथयति सामान्यस्य भेदकः विशेषः प्रकारः। तर्हि प्रकारो नाम कः? नाम सामान्यस्य यः भेदकः भवति एवं खलु। तादृशः विशेषः अत्र प्रकारः विहितः उच्यते। स च अभिधानस्वभावात् क्रियाविषयकः एव गृह्यते। नाम प्रकारः प्रकृते नाम सामान्यस्य भेदकः प्रकारः प्रकृते क्रिया विषयकः एव गृह्यते। क्रियाविषयकः एव सः भवति इति उच्यते। तदाह क्रियाप्रकारेति मूले सूत्रार्थः द्रष्टव्यः। क्रियाप्रकारार्थे वर्तमानात् संख्याशब्दात् स्वार्थे धा स्यात् इति। एवं खलु। अतः स्वार्थे धा प्रत्ययः भवति अत्र। समीचीनं। क्रियायाः प्रकारार्थे विद्यमानः यः संख्यावाचकः शब्दः तस्मात् संख्यावाचकात् शब्दात् स्वार्थे धा प्रत्ययः भवति इति अर्थो भवति। विशेषेण इतोपि अस्य अर्थस्य स्पष्टता एतत् उदाहरणसमये अस्माकं भविष्यति। समीचीनं। तर्हि तत्र उदाह्रियते चतुर्धा पञ्चधा इति द्वयोः उदाहरणयोः सिद्धिः तत्र दर्शिता वर्तते। नाम उदाहरणद्वयं मूले प्रदत्तं वर्तते। चतुर्धा पञ्चधा इति सम्यक्। कथं विग्रहः? चतुर्भिः प्रकारैः इति विग्रहः भविष्यति। क्व चतुर्धा इति? तर्हि चतुर् इत्यस्मात् शब्दात् धा प्रत्ययः। चतुर्धा अव्ययं भवति इदमपि। पञ्चधा अत्रापि पञ्चभिः प्रकारैः इति अव्ययं भवति। एवं खलु। तर्हि तत्र व्याख्याता कथयति गच्छति इत्यादि क्रियापदम् अध्याहार्यं। नाम चतुर्धा गच्छति पञ्चधा गच्छति। नाम चतुर्धा पञ्चधा इति उदाहरणं यद्दत्तं मूले तस्य स्पष्टीकरणाय अथवा स्पष्टतया अवगमनाय गच्छति इति इत्यादिः काचित् क्रिया तत्र अध्याहृत्य योजनीया इति यस्याः औचित्यं भवेत् प्रसङ्गानुरोधेन। कथयति चतुष्प्रकाराः गमनादिक्रिया चतुष्प्रकारका गमनादिक्रिया इति बोधः इति। नाम सः यद्गमनं कुर्वन् वर्तते तद्गमनं चतुर्भिः प्रकारैः तेन क्रियमाणं वर्तते। एवं खलु। अग्रे कथयति नवधा द्रव्यम् इत्यादावपि भवति इत्यादि क्रियापदम् अध्याहार्यम्। नवधा द्रव्यम् इत्यादौ अपि भवति। इत्यादौ अपि कथम् अतः अवगन्तव्यः? नवधा द्रव्यम् इत्यादौ अपि भवति इत्यादि क्रियापदम् अध्याहार्यम्। अर्थात् नवधा भवति इति काचित् क्रिया तत्र अध्याहार्या। ततः परम् अत्र धा प्रत्ययः वक्तव्यः। अतः नवधा इत्यादीनि रूपाणि अपि सिद्ध्यन्ति इति भावः। समीचीनम्। एतावान् विशेषः अस्मिन् सूत्रे वर्तते। एतावानेव च विशेषः
अद्यतनपाठे अस्माभिः अवलोक्यते। अग्रिमं सूत्रमादाय वयम् अग्रिमे पाठे उपस्थिताः भवामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलम् अत्रैव कुर्मः। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च तद्धितेषु प्रागिवीयप्रकरणस्यास्य अस्माकं क्रमे तत्र द्वितीयः एषः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।